चतुस्सागरपर्यन्तम् गोब्राह्मणेभ्यः शुभम् भवतु। वासिष्ठमैत्रावरुणकौण्डिन्यत्रजाऋषेज प्रवरान्वितवसिष्ठगोत्रोद्भवस्य वसिष्ठगोत्रोद्भवाय नाभागमहाराजवर्मणो नप्त्रे चतुस्सागरपर्यन्तम् गोब्राह्मणेभ्यः शुभम् भवतु। वासिष्ठमैत्रावरुणकौण्डिन्यत्रजाऋषेज प्रवरान्वितवसिष्ठगोत्रोद्भवस्य वसिष्ठगोत्रोद्भवाय अजमहाराजवर्मणः पौत्राय चतुस्सागरपर्यन्तम् गोब्राह्मणेभ्यः शुभम् भवतु। वासिष्ठमैत्रावरुणकौण्डिन्यत्रजाऋषेज प्रवरान्वितवसिष्ठगोत्रोद्भवस्य वसिष्ठगोत्रोद्भवाय दशरथमहाराजवर्मणः पुत्राय चतुस्सागरपर्यन्तम् गोब्राह्मणेभ्यः शुभम् भवतु। वासिष्ठमैत्रावरुणकौण्डिन्यत्रजाऋषेज प्रवरान्वितवसिष्ठगोत्रोद्भवस्य वसिष्ठगोत्रोद्भवाय श्रीरामचन्द्रस्वामिने साक्षात् महाविष्णुस्वरूपाय कन्यार्थिने वराय सीतादेवी प्रवरम् चतुस्सागरपर्यन्तम् गोब्राह्मणेभ्यः शुभम् भवतु। आङ्गीरसायास्य गौतमत्र्या ऋषेज प्रवरान्वितगौतमसगोत्रोद्भवस्य गौतमसगोत्रोद्भवे स्वर्णरोममहाराजवर्मणो नप्त्रे चतुस्सागरपर्यन्तम् गोब्राह्मणेभ्यः शुभम् भवतु। आङ्गीरसायास्य गौतमत्र्या ऋषेज प्रवरान्वितगौतमसगोत्रोद्भवस्य गौतमसगोत्रोद्भवे ह्रस्वरोममहाराजवर्मणः पौत्रे चतुस्सागरपर्यन्तम् गोब्राह्मणेभ्यः शुभम् भवतु। आङ्गीरसायास्य गौतमत्र्या ऋषेज प्रवरान्वितगौतमसगोत्रोद्भवस्य गौतमसगोत्रोद्भवे जनकमहाराजवर्मणः पुत्रे चतुस्सागरपर्यन्तम् गोब्राह्मणेभ्यः शुभम् भवतु। आङ्गीरसायास्य गौतमत्र्या ऋषेज प्रवरान्वितगौतमसगोत्रोद्भवस्य गौतमसगोत्रोद्भवे सीतादेवी नाम्नीं साक्षात् महालक्ष्मी स्वरूपिणीं वरार्थिनीं कन्याम्।